वास्तु पुरुषाय विद्महे भूमिपुत्राय धीमहि तन्नो वास्तु प्रचोदयात्। करिष्यमानस्य कर्मणः निर्विघ्नेन परिसमाप्त्यर्थम् आदौ श्रीमहागणपतिं ध्यायामि। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। सुमुखश्च एकदन्तश्च कपिलो गजकर्णकः लम्बोदरश्च विकटो विघ्नराजो विनायकः धूमकेतुर्गणाध्यक्षो बालचन्द्रो गजाननः। द्वादशैकानि नामानि यः पठेत् शृणुयादपि। विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। अभीप्सितार्थसिद्ध्यर्थम् पूजितो यः सुरासुरैः सर्वविघ्नहरस्तस्मै गणाधिपतये नमः। अनेन ध्यानेन महागणपतिः प्रीयताम्। वास्तुपुरुषध्यानम् पूर्वमासीन्महानुग्रहः सर्वभूतभयङ्करः सदेवैर्निहतो भूमौ स वास्तुपुरुषः स्मृतः। यावद्भूमिस्थिरा लोके तावद्वास्त्वसुरस्थितः। संहारे तु लयं याति देवैः सर्वग्रहादिभिः। विस्तरोऽस्य समन्ताश्च शतकोटिस्तु योजनः। संस्थितोऽसौ धरां व्याप्य प्रोत्थानः कृष्णवर्णकः। वास्त्वीशनामा असुरोऽधिकायो देवैः पुरा दत्तवरोऽभिपूज्यः। शेतेश भूम्यां प्रविसार्य पादौ हस्तौ तथाधो वदनः सदैव। ईशानस्य शिरो निवेशितमभूत् वास्तोष्पतेर्मारुते। बन्धौ चापि करद्वयं पदयुगम् नक्तं चराशास्थितम्। अन्धकासुरसङ्ग्रामे पुरा क्रुद्धस्य शूलिनः अपतत्स्वेदपानीयं ललाटाद्भुवि भीषणम्। आकुञ्चितकरं वास्तुम् उत्थानमसुराकृतिम् स्मरेत् पूजासु कुड्यादि निवेशेत्वधराननम्। जानुनीकोत्पराशक्ते दिशि वातहुताशयोः मैत्र्यां पादपुटौ रौद्र्यां शिरोस्य हृदयेऽञ्जलिः। सङ्कल्पः शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्न उपशान्तये। ममोपात्त समस्त
दुरितक्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थम् शुभे शोभने मुहूर्ते आद्यब्रह्मणः द्वितीयपरार्धे श्वेतवराहकल्पे वैवस्वतमन्वन्तरे अष्टाविंशतितमे कलियुगे प्रथमे पादे जम्बूद्वीपे भारतवर्षे भरतखण्डे मेरोः दक्षिणे पार्श्वे शकाब्दे अस्मिन् वर्तमाने व्यावहारिके प्रभवादिषष्टिसंवत्सराणां मध्ये नाम संवत्सरे अयने ऋतौ मासे पक्षे शुभतिथौ वासरयुक्तायां नक्षत्रयुक्तायां शुभयोग शुभकरण एवं गुण विशेषण विशिष्टायाम् अस्यां शुभतिथौ ममोपात समस्त दुरितक्षयद्वारा श्री परमेश्वर प्रीत्यर्थम् विशेषतः अस्माकं सहकुटुम्बानां क्षेमस्थैर्य वीर्यविजय आयुरारोग्य ऐश्वर्याणामभिवृद्ध्यर्थम् धर्मार्थकाममोक्ष चतुर्विध फलपुरुषार्थसिद्ध्यर्थम् इष्टकाम्यार्थसिद्ध्यर्थम् सर्वाभीष्टशान्त्यर्थम् सर्वाभीष्टसिद्ध्यर्थम् समस्त मङ्गलावाप्त्यर्थम् अस्मिन् गृहे विद्यमान दारुपाषाणादि समस्त गृहनिर्माण उपकरणद्वारा जनित सकलदोष शापादिनिवृत्त्यर्थम् आदित्यादि नवग्रहदेवतानाम् अनिष्टनिरसनद्वारा शुभफलप्रदातृत्वसिद्ध्यर्थम् हितदृष्टि अहितदृष्टि परदृष्टि क्रूरदृष्टि वञ्चकदृष्ट्यादि सकलदृष्टिबाधा उपशमनार्थम् हितशत्रु अहितशत्रु परशत्रु अन्तःशत्रु बहिःशत्रु स्नेहशत्रु इत्यादि समस्त शत्रुबाधा निरसनार्थम् अस्मिन् गृहे निवसितानां मनसि दुःखं विना कष्टं विना पापं विना सुखजीवनप्राप्त्यर्थम् धनकनक वस्तुवाहन लक्ष्मीकटाक्षसिद्ध्यर्थम् शङ्खनिधि पद्मनिधि सहित कुबेरसम्पदवाप्त्यर्थम् श्रुति स्मृति पुराणोक्त फलप्राप्त्यर्थम् मम पुत्रपौत्रादिसहितस्य अस्मिन् नूतनगृहे चिरकाल सुखनिवासार्थम् नानाविधरोगादि सर्वोपद्रवशान्त्यर्थम् सम्पदायुरारोग्य द्विपद चतुष्पद नानाविध हिंसादोष परिहारद्वारा वास्तोः शुभदा संसिद्धये वास्तुशान्तिमन्त्रजपपूजां करिष्ये अपौपस्पृश्य पुण्याहवाचनम् इमं मे वरुणश्रुधीहवमद्याजमृणय वामवस्युराजगे तत्त्वायामि ब्रह्मणा वन्दपानस्तदाशास्ते यजमानो हविद्भिः अहेणमानो वरुणेह भोद्युरुषगुं समान आयुः प्रमोषीः अस्मिन् कुम्भे वरुणं ध्यायामि आवाहयामि अर्घ्यं समर्पयामि पाद्यं समर्पयामि आचमनीयं समर्पयामि स्नानं समर्पयामि वस्त्रं समर्पयामि गन्धान् धारयामि पुष्पैः पूजयामि ॐ वरुणाय नमः ॐ
चेतसे नमः ॐ अपाम्पतये नमः ॐ सुरूपिणे नमः ॐ तीर्थराजाय नमः ॐ मकरवाहनाय नमः ॐ जलाधिपतये नमः ॐ पाशहस्ताय नमः ॐ वरुणाय नमः नानाविध परिमळ पत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि कदलीफलं निवेदयामि कर्पूरनीराजनं दर्शयामि समस्त राजोपचार देवोपचारान् समर्पयामि पुण्याहवाचन जपकर्मणि सर्वेभ्यः ब्राह्मणेभ्यो नमः ॐ दधिक्राविण्डो अकारिषन् जिष्णोरश्वस्य वाजिनः सुरभिनो मुखाकरत्प्रणआयो पुंसितारिषत् आपोहिष्टामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वः शिवतमोरथस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामभोजस्य क्षयाय जिन्वत आपो जनयता जनः हिरण्यवर्णाश्रुजः पावकायाशु जातः कश्यपोजास्मिन्द्रः अग्नीयागर्भं दधिरे विरूपास्तान आपः सर्गस्यो न भवन्तो यासागुं राजा वरुणो जाति मध्ये सत्यानृते अपपश्यन् जनानाम् मधुश्च्युतस्तु च योजाः पावकास्तान आपः सर्गस्यो न भवन्तो यासान् देवादिविगृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोन्दन्ति शुक्रास्तान आपः सर्गस्यो न भवन्तो शिवेन मा चक्षुषा पश्यता पश्यवजातनुवोपस्पृशतस्त्वचं मे सर्वागुम् अग्नेगुं रक्षुसदो हुवे भोमयि वर्चो बलमोजो निधत्ता पवमानः सुवर्जनः पवित्रेण विचर्षणिः यः पोदास पुनातु मा पुनन्तु मा देवजनाः पुनन्तु मनवोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवते पवित्रेण पुनाहि मा शुक्रेण देवदीद्यते अग्ने क्रत्वा क्रतोगुं वृणो यत्ते पवित्रमर्चिषि अग्ने विदतमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण समेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनती देव्यागात् यस्मै पक्मीस्तनवो वीतपृष्ठाः तया वदन्तः सदमाद्येषु वयग्स्यामपतयोरधीनाम् वैश्वानरो रश्मिभिर्मा पुनातु वातप्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋचावरीरज्ञिरे मा पुनीताम् बृहद्भिः सवितस्त्रिभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः येन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संवृतगं रसं सर्वगं सपूतमश्नाति सुदितं मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः संवृतगं रसं तस्मै सरस्वती दुघे क्षीरगं सर्पिर्मधूधकं पावमानी स्वस्तयनीः सुदुघाधिपयस्वतीः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगं हितं पावमानीर्दिशन्तु नः इमं लोक अथो अमुं कामान् समर्दयन्तु नः देवीर्देवैः समाभृताः पावमानी स्वस्तयनीः सुदुघाहि घृतश्च्युतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगं हितं येन देवाः पवित्रेण आत्मानं पुनते सजा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रं सदोद्यामगं हिरण्मयं तेन ब्रह्मविदो भयं भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्त्या वरुणः समीच्या यमो राजा प्रभृणाभिः पुनातु मा
जातवेदा भूर्जयन्त्या पुनातु भूद्भुवः सुवः तच्छैलोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये देवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वञ्जिगातु भेषजम् शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्तिः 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 तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविद्भिः अहेडमानो वरुणेह भोद्विरुषगुं समान आयुः प्रमोषीः वरुणाय नमः वरुणं यथास्थानं प्रतिष्ठापयामि पुण्याहजलेन समस्तद्रव्यानि प्रोक्ष्य कलशपूजा कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रिताः मूले तत्र स्थितो ब्रह्म मध्ये मातृगणाः स्मृताः कुक्षौ तु सागराः सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽथ यजुर्वेदः सामवेदोऽप्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः आयान्तु देवपूजार्थं दुरितक्षयकारकाः आवाहनम् अस्मिन् कुम्भे लक्ष्मीनारायणं ध्यायामि ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् अस्मिन् कुम्भे लक्ष्मीनारायणमावाहयामि अस्मिन् कुम्भे वाणी हिरण्यगर्भं ध्यायामि ॐ वेदात्मनाय विद्महे हिरण्यगर्भाय धीमहि तन्नो ब्रह्म प्रचोदयात् ॐ वाग्देव्यै च विद्महे ब्रह्मपत्न्यै च धीमहि तन्नो वाणी प्रचोदयात् अस्मिन् कुम्भे वाणी हिरण्यगर्भमावाहयामि अस्मिन् कुम्भे गौरी महेशं ध्यायामि ॐ तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ॐ गणाम्बिकायै विद्महे महातपायै धीमहि तन्नो गौरी प्रचोदयात् अस्मिन् कुम्भे गौरी महेशमावाहयामि अस्मिन् कुम्भे वास्तुपुरुषं ध्यायामि ॐ वास्तोऽश्पते प्रतिजानीह्यस्मान् स्वावेशो अनमीवो भवानः यत्वे महे प्रतितं नो जुषस्व शन्न जेधि द्विपदे सञ्चतुष्पदे ॐ वास्तुपुरुषाय विद्महे भूमिपुत्राय धीमहि तन्नो वास्तु प्रचोदयात् अस्मिन् कुम्भे वास्तुपुरुषमावाहयामि अस्मिन् कुम्भे दुर्गां ध्यायामि ॐ जात
वेदसे सुनवामसो ममराति यतो निजहाति वेदः स नः परिषदति दुर्गानि विश्वानावेव सिन्धुं दुरितात्यग्निः ॐ कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गी प्रचोदयात् अस्मिन् कुम्भे दुर्गामावाहयामि अस्मिन् कुम्भे महागणपतिं ध्यायामि ॐ गणानान्वा गणपतिगुं हवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पतः नः शृण्वन्नोतिभिः सीदसादनम् ॐ तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् अस्मिन् कुम्भे महागणपतिमावाहयामि अस्मिन् कुम्भे क्षेत्रपालकं ध्यायामि ॐ क्षेत्रस्य पतिना वयगुम्भितेनेव जयामसि गामश्वं पोषयित्वा शनो मृडातीदृशे अस्मिन् कुम्भे क्षेत्रपालकमावाहयामि अस्मिन् कुम्भे अभयङ्करं